श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् एकोनविंशत्यधिकशततमः सर्गः। सम्प्राप्त सायंकालमुपश्लोक यन्त्य अनुसूया स्वदत्ताभरणैर्विभूषिताङ्गीं वैदेहीं रामान्तिकं प्रैषीत्। दिव्याभरणभासुरां सीतां विलोक्य विस्मयमानं रामं सीता अनसूयावृत्तं निवेद्य तदुपागमं न्यवेदित्। तापस्सैरचितो रामस्तत्र तत्रा त्रिमुषित्वा प्रातः पुरोगमनात् मुनीनां पप्रच्छ। स्वेभ्यो जातं राक्षसोपद्रवं निवेदयन् तस्ते तेषां निधनं प्रार्थयेरं। तथा मुनिदर्शितपतेन त्रयस्ते दण्डकां प्राविशन्। अनसूया तु धर्मज्ञा श्रुत्वा तां महतीं कथाम् पर्वश्वजत बाहुभ्यां शिरस्याग्राय मैथिलीं। व्यक्ताक्षरपदं चित्रं भाषितं मधुरं त्वया यथा स्वयंवरं वृत्तं तत्सर्वं च श्रुतं मया। रमेयं कथया ते तु दृढं मधुरभाषिणी। रविरस्तगतः श्रीमानुपा उपोह्य रजनीं शुभां। दिवसं परिकीर्णानामाहारार्थं पतत्रिणां संध्याकाले निदीनानां निद्रार्थं श्रूयते ध्वनिः। एते चाप्यभिषेकार्त्र मुनयः कलशोध्यताः सहिता उपवर्तन्ते सलीलाप्लुतवल्कलाः। अग्निहोत्रे च ऋषिणा हुते च विधिपूर्वकं कपोताङ्गारुणो धूमो दृश्यते पवनोद्धतः। अल्पपर्णाहि त्वरवो घनीभूता समन्ततः। विप्रकृष्टेन्द्रिये देशेन प्रकाशन्ति वैदिशः। रजनी चरसत्वानि प्रचरन्ति समन्ततः। तपोवन मृगा ह्येते वेदितीर्थेषु शेरते। संप्रवृत्ता निशासीते नक्षत्र समलंकृता। ज्योत्स्ना प्रावरणश्चन्द्रो दृश्यते अभ्युदितो अंबरे। गम्यताम् अनुजानामि रामस्यानुचरी भव। कथयन्त्याहि मधुरं त्वयाहमपि तोषिता। अलङ्कुरु च तावत्त्वं प्रत्यक्षं मम मैथिली। प्रीतिं जनय मे वत्से दिव्यालङ्कारशोभिनी। सा तदा समलङ्कृत्य सीता सुतोपमा प्रणम्य शिरसा पादौ रामं त्वभिमुखीययौ। तथा तु भूषितां सीतां ददर्श वदतां परः। राघवः प्रीतिदानेन तपस्विन्या जहर्ष च त्यवेदयत्ततः सर्वं सीता रामाय मैथिली। प्रीतिदानं तपस्विन्या वसनाभरणस्रजाम्। प्रहृष्टस्तद्भवद्रामो लक्ष्मणश्च महारथः। मैथिल्या सत्क्रियां दृष्ट्वा मानुषेषु सुदुर्लभां। ततः स शर्वरीं प्रीतः पुण्यां शशिनिभाननाम्। अच्युतस्तापसै सर्वैरुवास रघुनन्दनः। तस्यां रात्यां व्यतीतायामभिषित्य हुताग्निकान्। आपृच्छेतां नरव्याघ्रौ तापसान्वनयो गोचरान्। तावूचुस्ते वनचरास्तापसा धर्मचारिणः। वनस्य तस्य सञ्चारं राक्षसैः समपि
samabiplutam rakshamsi purushadani nana rupani raghava vasantyasmin maharanye vyalascha rudirashanah उच्छिष्टं वा प्रमत्तं वा तापसं ब्रह्मचारिणम् अदन्त्यस्मिन् महारण्ये तान् निवारय राघव एष पन्ता महर्षीणां फलान्याहरतां वने अनेन तु वनं दुर्गं गन्तुं राघवते क्षमम् इति रितः प्राञ्जलिभिस्तपस्वीर्द्विजैः कृतस्वत्ययनः परन्तपः वनं सभार्यः प्रविवेश राघवः स लक्ष्मणः सूर्य इवाभ्रमण्डलम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे एकोनविंशतिक शततमः सर्गः।